नमामि श्री वेंकटेशं सर्वानिष्टनिवारकं सर्वाभीष्टप्रदं श्रीशं रामार्याभीष्टदैवतं यत्कृपा कारुण्यबलात् श्रीमध्वशास्त्रं भाति मया अस्तु एषा भक्तियुक्ता रामाचार्यगुरुपादयोः सेवा। नमो भगवते तस्मै सर्वतः परमायते सर्वप्राणिहृदिस्थाय वामनाय नमो नमः। पूर्वतन उपन्यासे न केवलं पूर्वत्र उक्त भगवतः सर्वोत्तमत्वेन पूर्वपूर्वस्मात् उत्तरोत्तरेषाम् उत्तमत्वेन ध्यानं कार्यं, परन्तु पूर्वपूर्वेषाम् उत्तरोत्तर नियतत्वञ्च अपि इति ज्ञातवन्तः स्म। अथ प्रथमाध्यायस्य तृतीयावल्यां 14 मन्त्रः। अनेन मन्त्रेण वेदपुरुषः स्वयं साधूनां हितम् उपदिशति। अयं मन्त्रः 38 अक्षराण्योपेत विराट् बृहती छन्दोबद्धः। श्रुतिमन्त्रः अस्ति उत्तिष्ठत जाग्रत प्राप्य वरान् निबोधत क्षुरस्य धारा निशिता दुरत्यया दुर्गं पतस्तत् कवयो वदन्ति। वेदपुरुषः स्वयं साधूनां हितम् उपदिशति। उत्तिष्ठत इति। हे अधिकारिणः साधवः, उत्तिष्ठत अज्ञानाख्य निद्रा पर्यंकात् संसारात् शीघ्रम् उत्तिष्ठ। नानाविध विषयचिन्तान् अविद्यासुप्ताश्च निवृत्ता भवत। जाग्रत जागृद आलस्यं मुञ्चत। अज्ञानाख्य स्वापं बहिष्कुरुत। वरान् प्राप्य निबोधत। वरान् उत्तमाचार्यान् प्राप्य पूर्वोक्त देवता तारतम्यानुसारेण भगवन्तं निबोधत नितरां बुद्ध्यध्वम्। उत्तिष्ठत जाग्रत वरान् प्राप्य निबोधत। किमर्थं भगवत् बोधः संपादनीयः? संसार निवृत्तेः कारणान्तरेणापि संभवात् इत्यत आह क्षुरस्य धारा निशिता दुरत्यया। इयं संस्कृतिः क्षुरस्य केशनिकृन्तन साधनस्य धारा इव निशिता अतितीक्ष्णा बहुशः दुःखकारिणी। अतएव दुरत्यया दुःखेन अत्येतव्या तर्तव्या। भगवत् ज्ञानं विना अत्येतुम् अशक्या। अस्तु एवं संहृतिः भगवत् ज्ञाननिवृत्त्या। भगवत् ज्ञानार्थम् उत्थानादिकं कुतः? तत् सुलभोपायान्तरेण अपि स्यात् इत्यत आह दुर्गं पतस्तत् कवयो वदन्ति। तत्पथः तत्संस्कृति निवर्तकं ब्रह्मपथः श्रवणमननध्यानरूपात् वैराग्यभक्त्यादि अंगसहितान् मार्गात् दुर्गम अतिक्रम्य
क्लेशेन ज्ञेयम्। तथा अर्चिरादिरूपात् अति आयास संपाद्यान् मार्गात् दुर्गम अति यत्नेन गम्यं प्राप्यञ्च इति कवयो वदन्ति, कवयो ज्ञानिनः वदन्ति। न च तस्य ज्ञानप्राप्तिः सुलभोपाया साध्या, न च तत् ज्ञानप्राप्ति विना निःशेषबन्धनिवृत्तिः भवति। अतः उत्तिष्ठत जाग्रत इत्यादि उक्तिः युक्ता इति। उत्तिष्ठत जाग्रत प्राप्य वरान् निबोधत क्षुरस्य धारा निशिता दुरत्यया दुर्गं प्रतस्तत् कवयो वदन्ति। अथ प्रथमाध्यायस्य तृतीयावल्यां 15 मन्त्रः। अयं मन्त्रः पूर्वोक्तदुर्गमम् उपपादयितुं भगवन्तस्य इतरवैलक्षण्यं वदन् आचार्योपदेशेन श्रवणादिभिः भगवन्तं निश्चित्य तत् अपरोक्षजप्रसादद्वारा मोक्षसाधनं प्रतिपादयति। अयं मन्त्रः 48 अक्षराण्योपेत जगति छन्दोबद्धः। श्रुतिमन्त्रः अस्ति अशब्दम् अस्पर्शम् अरूपम् अव्ययम् तथा रसम् नित्यम् अगन्धवच्च यत् अनादि अनन्तं महतः परं ध्रुवं निचाय्य तं मृत्युमुखात् प्रमुच्यते। कथं ब्रह्मणः दुर्गमत्वम् इत्यतः शब्दादि अनामकत्वेन श्रोत्रादि अविषयत्वात् आह अशब्दम् इति। तत्ब्रह्म अशब्दम् शब्दगुणहीनम् इत्थम् इति शब्द अवेद्यञ्च अत्याश्चर्यवस्तुत्वात् अस्पर्शम् स्पर्शगुणहीनम् अतएव त्वग्विषयत्वहीनम् अरूपम् अतएव चक्षुर्गोचरत्वहीनम् भौतिकरूपराहित्यात् एव अव्ययम् नाशहीनम्। ओम रूपादिमत्वाच्च विपर्ययो दर्शनात् ओम द्वितीयाध्याये द्वितीयपादे 15 सूत्रे भौतिकरूपादिमत एव अनित्यत्वमुक्तेः। तथा रसम् नित्यम् अगन्धवच्च तथा अरसम् रसगुणवर्जितञ्च अतएव रसनेन्द्रिय अविषयम् अगन्धवत् नित्यम् गन्धवत् न अतएव घ्राण अविषयश्च। बन्धनिवर्तकं तज्ज्ञानं केन मार्गेण भवति इत्यतो दुर्गं पथ इत्युक्तम् आह। अनादि अनन्तं महतः परं ध्रुवम् अनादि अनन्तं आदि अन्तवर्जितं महतो
महत्तत्त्वाभिमानि चतुर्मुखात् परं ध्रुवं शश्वदेकप्रकारम् तं निचाय्य मृत्युमुखात् प्रमुच्यते। तं तारतम्यान्तगत्वेन प्राग् उक्तपुरुषं निचाय्य विचार्य श्रवणादिभिः निश्चित्य अपरोक्षज प्रसादद्वारा मृत्युमुखात् संसृतिबन्धात् प्रमुच्यते प्रकर्षेण मुच्यते। शब्दादि अवेद्योपि भगवान् सदाचार्य सहायलब्ध श्रवण मनन ध्यान आवृत्त्या प्रसन्नः स्वापरोक्षं दत्त्वा बन्धात् मोचयति इति भावः। तत्र आह सूत्रकारः ओम प्रकाशश्च कर्मण्यभ्यासात् ओम तृतीयाध्याये द्वितीयपादे षट्विंशतिसूत्रः इदम्। अत्र महतः परात् अव्यक्तात् परम् इति वक्तव्येपि अव्यक्त्याभिमानिन्याः स्वभार्याः श्रियः परत्वं सिद्धम् इति महतः परम् इत्येव उक्तं। तथा उक्तं भाष्ये स्वभार्यायाः परत्वं सिद्धम् इति महतः परम् इत्येव उक्तम् इति। तेन महत्परत्वं लिंगात् अव्यक्तत्वमेव अत्र निचाय्य वाक्येन कथ्यत इति प्रयुक्तम्। तद् आह द्वितीयाध्याये चतुर्थपादे पंचमसूत्रे ओम वदतीति चेन्न प्राज्ञो हि ओम इति। अशब्दम् अस्पर्शम् अरूपम् अव्ययम् तथा रसम् नित्यम् अगन्धवच्च यत् अनाद्यनन्तं महतः परं ध्रुवं निचाय्य तं मृत्युमुखात् प्रमुच्यते। अथ प्रथमाध्यायस्य तृतीयावल्यां षोडशः मंत्रः। अत्र वेदपुरुषः पूर्वोक्त विद्यां प्रवचन श्रवणयोः फलोक्तिपूर्वकम् उपसंहरति। अयं मंत्रः अनुष्टुपछन्दोबद्धः। नाचिकेतमुपाख्यानं मृत्युप्रोक्तं सनातनम् उक्त्वा श्रुत्वा च मेधावी ब्रह्मलोके महीयते। एवं वेदपुरुषः यमनचिकेतसः संवादम् अनूद्य साधुशिक्षाञ्च कृत्वा एतत् विद्या प्रवचन श्रवणयोः फलोक्तिपूर्वकम् उपसंहरति। नाचिकेतम् इति सनातनं मृत्युप्रोक्तं नाचिकेतम् उपाख्यानं सनातनम् अनादिकालतः इत्थम् एव आगतं मृत्युप्रोक्तं नाचिकेतं नचिकेतसः संबन्धे उपाख्यानं तच्चरितं प्रतिपादक ग्रन्थसन्दर्भः श्रुत्वा उक्त्वा च मेधावी ज्ञानी ब्रह्मलोके विष्णुलोके महीयते। नाचिकेतमुपाख्यानं मृत्युप्रोक्तं सनातनम् उक्त्वा श्रुत्वा च मेधावी
ब्रह्मलोके महीयते। अथ प्रथमाध्यायस्य तृतीयावल्याम् अन्तिमः मन्त्रः। अयं मन्त्रः एतत् विद्या देशकालविशेषस्तोत्रवत् पठितुः मोक्षफलम् आप्नोति इति प्रतिपादयति। अयं मन्त्रः गद्यवाची अतो न छन्दोन्वेषणं वर्तते। य इमं परमं गुह्यं श्रावयेत् ब्रह्मसंसदि प्रयतः श्राद्धकाले वा तदानन्त्याय कल्पते इति। य इमं परमं गुह्यं प्रयतः प्रयत्नपूर्वकः ब्रह्मसंसदि श्राद्धकाले वा श्रावयेत् तदा अनन्त्याय कल्पते तस्य मोक्षसाधनीभूतो भवति। द्विरुक्तिः सर्वाध्यायार्थविधारणार्था आदरार्था वा इति। इमं परमं गुह्यं श्रावयेत् ब्रह्मसंसदि प्रयतः श्राद्धकाले वा तदानन्त्याय कल्पते इति प्रथमाध्यायस्य तृतीयावल्ली समाप्ता इति प्रथमोऽध्यायः। इदानीम् अत्र एव विरमामि। उर्वरितविषयम् अग्रे अनुकरिष्यामः। श्रीकृष्णार्पणमस्तु।